ॐ श्री गणेशाय नमः। अथ श्री लक्ष्मीनारायण कवचम्। श्री भैरव उवाच। अधुना देवि वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः। यं धृत्वा भगवान् देवः प्रसीदति परः पुमान्। यस्य धारणमात्रेण ब्रह्मा लोकपितामह। ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः। सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः। वायुश्च बलवान् लोके वरुणो यादसां पतिः। कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः। यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान्। जघान रावणान्दिश्च किं वक्ष्येऽहमतः परम्। कवचास्यास्य सुभगे कथितोऽयं मुनिः शिवः। त्रिष्टुप् छन्दो देवता च लक्ष्मीनारायणो मतः। रमा बीजं पराशक्तिस्तारं कीलकमीश्वरी। भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्री लक्ष्मीनारायण कवचस्य शिव ऋषिः त्रिष्टुप् छन्दः श्री लक्ष्मीनारायण देवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। अथ ध्यानम्। पूर्णेन्दुवदनं पीता वसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः। ह्सौः नेत्रेऽवताल्लक्ष्मी गोविन्दो जगतां पतिः। ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः। लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः। नारायणाय बाहु मे पातु लक्ष्मी गदाग्रजः। नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः। अं आं इं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। ॐ ऊं ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं ह्सौः लक्ष्मी नृसिंहकः। ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः। टं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चूरु नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे ह्सौः लक्ष्मी गदाधरः। शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्। लं शः पादु सदा पातु मूलं लक्ष्मी सहस्रपात्। ङं ञं गणं नं मं मे पातु लक्ष्मी सह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु। यमो मां दक्षिणे पातु नैऋत्यां निरृतिश्च मां। वरुणः पश्चिमां व्यानमां वायव्येवत मामरुत्। उत्तरे धनदः पायात् ऐशान्यामीश्वरोऽवतु। वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीशा परमार्थदा। अनन्तः पात्वधो नित्या मूर्ध्नि ब्रह्मावताश्च मां दश दिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरोऽवतात्सायं निषादो नरसिंहकः। सङ्कर्षणो अर्धरात्रि व्यात् प्रभाते व्यात् त्रिविक्रमः। अनिरुद्धः सर्वकालं विक्ष्वक्सेनस्य सर्वतः। रणे राजकुले द्यूते विवादे शत्रुसङ्कटे। ॐ ह्रीं ह्रसौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु। ॐ ॐ ॐ रणराजचौरिरिपुतः पायाश्च मां केशवः। ह्रीं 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 हः हः हसौ हस हसौ वहनेर्वतान् माधवः। ह्रीं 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 जलपर्वताग्निर्भयतः पायादनन्तो विभुः। श्रीं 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 सससासलं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्चरकाविधं लक्ष्मीनारायणश्रेष्ठं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेरात्रौ रतान्ते वैष्णोत्तमः। स्वप्ने वरप्रदः पश्ये लक्ष्मीनारायणं सुधीः। त्रिसन्ध्यं यः पठे नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्पूर्णं लभेत् मोक्षं ससाधकः। गन्धाष्टकेन विलिखेद्रवौ भूर्जै जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत्। धारयेद्गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजेत्याशु कल्याणी गृहमाविशेत्। वन्ध्या वा काकवन्ध्या वा मृदवत्सा च याङ्गना सा बन्धीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः। गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्या फलमवाप्नोति साधकः। बहुनोक्तेन किं देवी कवचाशास्य पार्वती विनानेन सिद्धिः शालमन्त्रस्यास्य महेश्वरी। सर्वागमरहस्याढ्यं तत्त्वात्तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्मा गोपनीयं सुयोनिवात्। श्रीलक्ष्मीनारायणाय प्रणमस्तु। श्रीलक्ष्मीनारायणस्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरि भक्तवत्सला लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामपरपूरका नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारणा ऋषिकेश नमस्तुभ्यं। त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युता जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदा पद्मधर श्रीवत्सलाञ्छना मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः तत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समो यथापि पापहर्ता। विज्ञापितं ते तदशेषसाक्षिन् मामुद्धरार्थं पतितं तवाग्रे। श्रीलक्ष्मीनारायणाय प्रणमस्तु। श्रीभैरव उवाच। अधुना देवि वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः। यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मा लोकपितामह। ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः। वायुश्च बलवान् लोके वर्णो यादसां पतिः कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः। यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणान्दिश्च किं वक्ष्येऽहमतः परं। कवचास्यास्य सुभगे कथितोऽयं मुनिः शिवः। त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः। रमा बीजं पराशक्तिस्तारं कीलकमीश्वरी। भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्री लक्ष्मीनारायण कवचस्य शिवऋषिः त्रिष्टुप्छन्दः श्री लक्ष्मीनारायण देवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। अथ ध्यानम्। पूर्णेन्दुवदनं पीता वसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः। ह्सौः नेत्रेऽवताल्लक्ष्मी गोविन्दो जगतां पतिः। ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः। लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः। नारायणाय बाहु मे पातु लक्ष्मी गदाग्रजः। नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः। अं आं इं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। ॐ ऊं ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं ह्सौः लक्ष्मी नृसिंहकः। ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः। टं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चूरु नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे हसौ लक्ष्मी गदाधरः। शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मीरथाङ्गभृत्। लंशः पातु सदा पातु मूलं लक्ष्मी सहस्रपात्। ङं ङं गणं नं मं मे पातु लक्ष्मी सह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु। यमो मां दक्षिणे पातु नैऋत्यां निरृतिश्च मां। वरुणः पश्चिमां व्यानमां वायव्येऽवतु मामरुत्। उत्तरे धनदः पायात् ईशान्यामीश्वरोऽवतु। वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः। सशूलाः सर्वदा पान्तु दिगीशा परमार्थदा। अनन्तः पात्वधो नित्य मूर्ध्नि ब्रह्मावताश्च मां। दश दिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरोऽवतात् सायं निशादौ नरसिंहकः। सङ्कर्षणो अर्धरात्रि व्यात् प्रभाते व्यात् त्रिविक्रमः। अनिरुद्धः सर्वकालं विष्वक्सेनश्च सर्वतः। रणे राजकुले द्यूते विवादे शत्रुसङ्कटे। ॐ ह्रीं ह्रसौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु। ॐ ॐ ॐ रणराजचौरिरिपुतः पायाश्च मां केशवः। ह्रीं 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 ह ह हसौ हस हसौ वह्निरवतान् माधवः। ह्रीं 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 जलपर्वताग्निर्भयतः पायादनन्तो विभुः। श्रीं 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 सससासलं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्चरकाविधं लक्ष्मीनारायणश्रेष्ठं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां। दशवारं पठेरात्रौ रतान्ते वैष्णवोत्तमः। स्वप्ने वरप्रदः पश्ये लक्ष्मीनारायणं सुधीः। त्रिसन्ध्यं यः पठे नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्पूर्णं लभेत् मोक्षं स साधकः। गन्धाष्टकेन विलिखेद्रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत्। धारयेद्गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन्। रणे रिपुन् विजित्याशु कल्याणी गृहमाविशेत्। वन्ध्या वा काकवन्ध्या वा मृदवत्सा च याङ्गना। सा बन्धीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः। गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन्। वर्णलक्षपुरश्चर्या फलमवाप्नोति साधकः। बहुनोक्तेन किं देवी कवचाशास्य पार्वती। विनानेन सिद्धिः शालमन्त्रस्यास्य महेश्वरी। सर्वागमरहस्याढ्यं तत्त्वा तत्त्वं परात्परम्। अभक्ताय न दातव्यं कुचैलाय दुरात्मने। दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं सुयोनिवत् श्रीलक्ष्मीनारायणाय प्रणमस्तु। श्रीलक्ष्मीनारायणस्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरि भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामपरपूरका नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युता जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदा पद्मधर श्रीवत्सलाञ्छना मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः तत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समो यथापि हि पापहर्ता। विज्ञापितं ते तदशेषसाक्षिन् मामुद्धरार्थं पतितं तवाग्रे। श्रीलक्ष्मीनारायणाय प्रणमस्तु। श्रीभैरव उवाच। अधुना देवी वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः। यं धृत्वा भगवान् देवः प्रसीदति परः पुमान्। यस्य धारणमात्रेण ब्रह्मालोकपितामह। ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः। सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः। वायुश्च बलवान् लोके वर्णो यादसां पतिः। कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः। यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान्। जघान रावणान्दिश्च किं वक्ष्येऽहमतः परं। कवचास्यास्य सुभगे कथितोऽयं मुनिः शिवः। त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः। रमा बीजं पराशक्तिस्तारं कीलकमीश्वरी। भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्री लक्ष्मीनारायण कवचस्य शिवऋषिः त्रिष्टुप्छन्दः श्री लक्ष्मीनारायण देवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। अथ ध्यानम्। पूर्णेन्दुवदनं पीता वसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः। ह्सौः नेत्रेवताल्लक्ष्मी गोविन्दो जगतां पतिः। ह्रीं नासां सर्वदा पातु। लक्ष्मी दामोदरः प्रभुः। श्रीं मुखां सततं पातु देवो लक्ष्मी त्रिविक्रमः। लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः। नारायणाय बाहु मे पातु लक्ष्मी गदाग्रजः। नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः। अं आं इं ऐं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। ॐ ऊं ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं रसौः लक्ष्मी नृसिंहकः। ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः। टं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चूरु नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे हसौ लक्ष्मी गदाधरः। शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मीरथाङ्गभृत्। लंशः पादु सदा पातु मूलं लक्ष्मी सहस्रपात्। ङं ञं गणं नं मं मे पातु लक्ष्मी सह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु। यमो मां दक्षिणे पातु नैऋत्यां निरृतिश्च मां। वरुणः पश्चिमां व्यानमां वायव्येऽवतु मामरुत्। उत्तरे धनदः पायात् ईशान्यामीश्वरोऽवतु। वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः। सशूलाः सर्वदा पान्तु दिगीशा परमार्थदा। अनन्तः पात्वधो नित्या मूर्ध्नि ब्रह्मावतास्य माम्। दश दिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरोऽवतात् सायं निशादौ नरसिंहकः। सङ्कर्षणो अर्धरात्रि व्यात् प्रभाते व्यात् त्रिविक्रमः। अनिरुद्धः सर्वकालं विष्वक्सेनश्च सर्वतः। रणे राजकुले द्यूते विवादे शत्रुसङ्कटे। ॐ ह्रीं ह्रसौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु। ॐ ॐ ॐ रणराजचौरिरिपुतः पायास्य मां केशवः। ह्रीं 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 ह ह हसौ हस हसौ वह्निरवतान् माधवः। ह्रीं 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 जलपर्वताग्निर्भयतः पायादनन्तो विभुः। श्रीं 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 सससासलं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्चरकाविधं लक्ष्मीनारायणश्रेष्ठं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेरात्रौ रतान्ते वैष्णवोत्तमः। स्वप्ने वरप्रदः पश्ये लक्ष्मीनारायणं सुधीः। त्रिसन्ध्यं यः पठे नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्पूर्णं लभेत् मोक्षं स साधकः। गन्धाष्टकेन विलिखेद्रवौ भूर्जे जपन्मनुं। पीतसूत्रेण संवेष्ट्य सौवर्णीनाथ वेष्टयेत् धारयेद्गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजेत्याशु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृदवत्सा च याङ्गना सा बन्धीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः। गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्या फलमवाप्नोति साधकः। बहुनोक्तेन किं देवी कवचाशास्य पार्वती विनानेन सिद्धिः शालमन्त्रस्यास्य महेश्वरी। सर्वागमरहस्याढ्यं तत्त्वा तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं सुयोनिवत्। श्रीलक्ष्मीनारायणाय प्रणमस्तु। श्रीलक्ष्मीनारायणस्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरि भक्तवत्सला लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामपरपूरका नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारणा ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युता जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदा पद्मधर श्रीवत्सलाञ्छना मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः तत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समो यथापि पापहर्ता। विज्ञापितं ते तदशेषसाक्षिन् मामुद्धरार्थं पतितं तवाग्रे। श्रीलक्ष्मीनारायणाय प्रणमस्तु। श्रीभैरव उवाच। अधुना देवी वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः। यं धृत्वा भगवान् देवः प्रसीदति परः पुमान्। यस्य धारणमात्रेण ब्रह्मालोकपितामह। ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः। सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः। वायुश्च बलवान् लोके वर्णो यादसां पतिः। कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः। यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान्। जघान् रावणान्दिश्च किं वक्ष्येऽहमतः परं। कवचास्यास्य सुभगे कथितोऽयं मुनिः शिवः। त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः। रमा बीजं पराशक्तिस्तारं कीलकमीश्वरी। भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्री लक्ष्मी नारायण कवचस्य शिव ऋषिः त्रिष्टुप् छन्दः श्री लक्ष्मी नारायण देवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। अथ ध्यानम्। पूर्णेन्दुवदनं पीता वसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः। ह्सौः नेत्रेऽवताल्लक्ष्मी गोविन्दो जगतां पतिः। ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः। लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः। नारायणाय बाहु मे पातु लक्ष्मी गदाग्रजः। नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः। अं आं इं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। ॐ ऊं ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं ह्सौः लक्ष्मी नृसिंहकः। ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः। टं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चूरु नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे ह्सौः लक्ष्मी गदाधरः। शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मीरथाङ्गभृत्। लं शः पातु सदा पातु मूलं लक्ष्मी सहस्रपात्। ङं ञं गणं नं मं मे पातु लक्ष्मी सह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु। यमो मां दक्षिणे पातु नैऋत्यां निरृतिश्च मां। वरुणः पश्चिमां व्यानमां वायव्येऽवतु मामरुत्। उत्तरे धनदः पायात् ईशान्यामीश्वरोऽवतु। वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीशा परमार्थदा। अनन्तः पात्वधो नित्या मूर्ध्नि ब्रह्मावताश्च मां। दश दिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरोऽवतात्सायं निशादौ नरसिंहकः। सङ्कर्षणो अर्धरात्रि व्यात् प्रभाते व्यात् त्रिविक्रमः। अनिरुद्धः सर्वकालं विष्वक्सेनश्च सर्वतः। रणे राजकुले द्यूते विवादे शत्रुसङ्कटे। ॐ ह्रीं ह्सौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु। ॐ ॐ ॐ रणराजचौरिरिपुतः पायाश्च मां केशवः। ह्रीं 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 ह ह ह्सौः हस ह्सौः वह्निरवतान् माधवः। ह्रीं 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 जलपर्वताग्निर्भयतः पायादनन्तो विभुः। श्रीं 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 सससासलं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्चरकाविधं। लक्ष्मीनारायणश्रेष्ठं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेरात्रौ रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदः पश्ये लक्ष्मीनारायणं सुधिः। त्रिसन्ध्यं यः पठे नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचीनपदस्तोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्पूर्णं लभेत् मोक्षं ससाधकः। गन्धाष्टकेन विलिखेद्द्रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेद्गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजेत्याशु कल्याणी गृहमाविशेत्। वन्ध्या वा काकवन्ध्या वा मृदवत्सा च याङ्गना सा बन्धीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः। गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्या फलमाप्नोति साधकः। बहुनोक्तेन किं देवी कवचाशास्य पार्वती विनानेन सिद्धिः शालमन्त्रस्यास्य महेश्वरी। सर्वागमरहस्याढ्यं तत्त्वात्तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्मा गोपनीयं सुयोनिवत्। श्रीलक्ष्मीनारायणाय प्रणमस्तु। श्रीलक्ष्मीनारायणस्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरि भक्तवत्सला लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामपरपूरका नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारणा ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युता जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदा पद्मधर श्रीवत्सलाञ्छना मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः तत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समो यथापि हि पापहर्ता। विज्ञापितं ते तदशेषसाक्षिन् मामुद्धरार्थं पतितं तवाग्रे। श्रीलक्ष्मीनारायणाय प्रणमस्तु। श्रीभैरव उवाच। अधुना देवी वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः। यं धृत्वा भगवान् देवः प्रसीदति परः पुमान्। यस्य धारणमात्रेण ब्रह्मा लोकपितामह। ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः। सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः। वायुश्च बलवान् लोके वरुणो यादसां पतिः। कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः। यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान्। जघान रावणान्दिश्च किं वक्ष्येऽहमतः परं। कवचास्यास्य सुभगे कथितोऽयं मुनिः शिवः। त्रिष्टुप् छन्दो देवता च लक्ष्मीनारायणो मतः। रमा बीजं पराशक्तिस्तारं कीलकमीश्वरी। भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्री लक्ष्मीनारायण कवचस्य शिव ऋषिः त्रिष्टुप् छन्दः श्री लक्ष्मीनारायण देवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। अथ ध्यानम्। पूर्णेन्दुवदनं पीता वसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः। ह्सौः नेत्रेऽवताल्लक्ष्मी गोविन्दो जगतां पतिः। ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः। लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः। नारायणाय बाहु मे पातु लक्ष्मी गदाग्रजः। नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः। अं आं इं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। ॐ ऊं ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं ह्सौः लक्ष्मी नृसिंहकः। ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मेश्वरः प्रभुः। टं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चूरु नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे ह्सौः लक्ष्मी गदाधरः। शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्। लं शः पादु सदा पातु मूलं लक्ष्मी सहस्रपात्। ङं ञं गणं णं मं मे पातु लक्ष्मी सह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु। यमो मां दक्षिणे पातु नैऋत्यां निरृतिश्च मां। वरुणः पश्चिमां व्यानमां वायव्येऽवतु मामरुत्। उत्तरे धनदः पायात् ऐशान्यामीश्वरोऽवतु। वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः। सशूलाः सर्वदा पान्तु दिगीशा परमार्थदा। अनन्तः पात्वधो नित्या मूर्ध्नि ब्रह्मावताश्च मां। दश दिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरोऽवतात् सायं निषादो नरसिंहकः। सङ्कर्षणो अर्धरात्रि व्यात् प्रभाते व्यात् त्रिविक्रमः। अनिरुद्धः सर्वकालं विक्षक्षेणस्य सर्वतः। रणे राजकुले द्यूते विवादे शत्रुसङ्कटे। ॐ ह्रीं ह्रसौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु। ॐ ॐ ॐ रणराजचौरिरिपुतः पायास्य मां केशवः। ह्रीं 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 हः हः हसौ हस हसौ वहनेर्वतान् माधवः। ह्रीं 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 जलपर्वताग्निर्भयतः पायादनन्तो विभुः। श्रीं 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 सससासलं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्चरकाविधं लक्ष्मीनारायणश्रेष्ठं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेरात्रौ रतान्ते वैष्णोत्तमः। स्वप्ने वरप्रदः पश्ये लक्ष्मीनारायणं सुधिः। त्रिसन्ध्यं यः पठे नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्पूर्णं लभेत् मोक्षं ससाधकः। गन्धाष्टकेन विलिखेद्रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत्। धारयेद्गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजेत्याशु कल्याणी गृहमाविशेत्। वन्ध्या वा काकवन्ध्या वा मृदवत्सा च याङ्गना सा बन्धीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः। गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्या फलमवाप्नोति साधकः। बहुनोक्तेन किं देवी कवचाशास्य पार्वती विनानेन सिद्धिः शालमन्त्रस्यास्य महेश्वरी। सर्वागमरहस्याढ्यं तत्त्वा तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्मा गोपनीयं सुयोनिवात्। श्रीलक्ष्मीनारायणाय प्रणमस्तु। श्रीलक्ष्मीनारायणस्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरि भक्तवत्सला लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामपरपूरका नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारणा ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युता जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदा पद्मधर श्रीवत्सलाञ्छना मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः तत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं। त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समो यथापि हि पापहर्ता। विज्ञापितं ते तदशेषसाक्षिन् मामुद्धरार्थं पतितं तवाग्रे। श्रीलक्ष्मीनारायणाय प्रणमस्तु।